अथ सप्तमं दशकम् एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवम् हि वैहायसीं वाणी मे नम शिश्रवश्रुतिसुखां कुर्वन्स्तपः प्रेरणां कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षूद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसां तेन त्वमाराधितः तस्मै दर्शितमानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखाभावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिःप्रकाशात्मके तप्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीप्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसद्गिरीटकटकाद्याकल्पदि प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभं छायारुणं कारणं विश्वेषां तव रूपमैक्षतविधिस्तप्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचिचक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसि तस्यन्तःप्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्भा उद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानम् तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्या चष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन्
बोधस्ते भवितान सर्गनिधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रदोष्य नितरां तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयः स भगवन्मदासयोल्लाघताम् इति श्रीमन्नारायणीये ब्रह्मणः जन्म तपः तथा वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते।